श्रीकृष्णसम्मोहनस्तोत्रम्। श्रीकृष्णं कमलपत्राक्षं दिव्याभरणभूषितं त्रिभङ्गीललिताकारम् अतिसुन्दरमोहनं भागं दक्षिणं पुरुषम् अन्यस्त्रीरूपिणं तदा शङ्खं चक्रं चाङ्कुशं च पुष्पबाणं च पङ्कजम् इक्षुचापं वेणुवाद्यं च धारयन्तं भुजाष्टकैः श्वेतगन्धानुलिप्ताङ्गं पुष्पवस्त्रत्रगुज्ज्वलं सर्वकामार्थसिद्ध्यर्थं मोहनं श्रीकृष्णमाश्रये। इति श्रीकृष्णसम्मोहनस्तोत्रं सम्पूर्णम्।